धनवान् लोके दीर्घायुरुपजायते यं यं कामयते कामं तं तं प्राप्नोति असंशयम् सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत् भूम्यन्तरिक्षदिव्यानां ग्रहाणां विनिवारणम् वृश्चिकोरगसम्भूत विशापहरणं परम् ब्रह्म राक्षस यक्षाणां दुरोत्सारणकारणम् भुजे वा तलपात्रे वा कवचं लिखितं शुभम् करमूले धृतं येन सिद्ध्येयुः कर्म सिद्धयः देवासुरमनुष्येषु स्वं स्वं एव जयं लभेत् एकसन्ध्यं त्रिसन्ध्यं वा यः पठेन्नियतो नरः।